श्रीजगदम्बिकायै नमः। अथ दशमोऽध्यायः। ध्यानम्। ॐ उत्तप्तहेमरुचिरां रविचन्द्रवहनि नेत्रान्धनुषशरयुताङ्कुशपाशशूलम् रम्यैर्भुजैश्च दधतीं शिवशक्तिरूपाम् कामेश्वरीं हृदि भजामि धृतेन्दुलेखाम्। ॐ ऋषिरुवाच निशुम्भं निहतं दृष्ट्वा भ्रातरं प्राणशम्मितम् अन्यमानं बलं चैव शुम्भा क्रुद्धो ब्रवीत् वचः बलाबलेवाद दुष्टे त्वं मा दुर्गे गर्वमावह अन्यासां बलमाश्रित्य युद्धशेयातिमानिनि। देवी उवाच एकैवाहं जगत्यत्र द्वितीया का ममापरा पश्यैता दुष्टमयेव विश्यन्तो मदविभूतयः। ततः समस्तास्तादेव्यो ब्रह्मणि प्रमुखालयम् तस्या देव्यास्तनो जगमु रेकैवासीत् तदाम्बिका। देव्युवाच अहं विभूत्या बहुभिः रूपैर्यदा स्थिता तत्संहृतं मयैकैव तिष्ठाम्याजो स्थिरो भव। ऋषिरुवाच ततः प्रववृते युद्धं देव्याः शुम्भस्य चोभयोः पश्यतां सर्वदेवानामसुराणां च दारुणम्। सर्वर्षैः शितैः शास्त्रैस्तथास्त्रैश्चैव दारुणैः तयोर्युद्धमभूत् भूयः सर्वलोकभयङ्करम्। दिव्यान्यस्त्राणि शतशो मुमुचेयान्यथाम्बिका बभञ्जतानि दैत्येन्द्रस्तत्प्रतिघातकर्तृभिः मुक्तानि तेन चास्त्राणि दिव्यानि परमेश्वरी बभञ्जलीलैवोग्र ओङ्कारोच्चारणादिभिः। ततः शतशतैर्देवी माक्षादयत शोषुरः सापि तत्कुपिता देवी धनुश्चिक्षेद चेषुभिः छिन्ने धनुषि दैत्येन्द्रस्तथा शक्तिमथाददे चिक्षेद देवी चक्रेण तामप्यस्य करे स्थिताम्। ततः खड्गमुपादाय शतचन्द्रं च भानुमद अभ्यधावत् तदा देवीं दैत्यानामधिपेश्वरः तस्यापतत् एवाशु खड्गं चिक्षेद चण्डिका धनुर्मुक्तैर्सितैर्वाणैर्चर्मचार्ककरामलम् हताश्वासा तदा दैत्यश्छिन्नधन्वा विशारथिः जग्राहमुद्गरं घोरं मम्बिका निधिनोद्यतः चिक्षेदापततस्तस्य मुदगरं निशितैः शरैः। तथापि शोभ्यधावदतां मुष्टिमुद्यम्य वेगवान् सा मुष्टिं पातयामास हृदये दैत्यपुङ्गवः। देव्यास्तं चापि सा देवी तलेनोरस्य ताडयत् तलप्रहाराभिहतो निपपात महीतले। स दैत्यराजः सहसा पुनरेव तथोत्थितः उद्पत्य च प्रगृह्योच्चैर्देवीं गगनमास्थितः। तत्रापि स निराधारा युधे तेन चण्डिका नियुद्धं खे तदा दैत्यश्चण्डिका च परस्परम्। चक्रतुः प्रथमं सिद्ध मुनिविस्मयकारकम् ततो नियुद्धं सुचिरं कृत्वा तेनाम्बिकासः उत्पात्य भ्रामयामाश चिक्षेपधरणीतले। सक्षिप्तो धरणीं प्राप्य मुष्टिमुद्यम्य वेगितः अभ्यधावद दुष्टात्मा चण्डिका निधिनेक्षया। तमायान्तं ततो देवी सर्वदैत्यजनेश्वरम्
जगत्यां पातयामाश भित्त्वा शूलेन वक्षसि सागतासु पपातोर्व्यां देवी शूलाग्रवीक्षतः चालयन् सकलां पृथिवीं साधुदीपां सपर्वतां ततः प्रसन्नमखिलं हते तस्मिन् दुरात्मनि जगस्वास्थ्यमतीवाप निर्मलं च भवन्नभः उत्पातमेघाशोल्काये प्रागासंस्थे समं ययुः सरितो मार्गवहनिस्तथा संस्तत्र पातिते ततो देवगणाः सर्वे हर्षनिर्भरमानसाः बभूर्निहते तस्मिन् गन्धर्वाललितं जगुः अवादयंस्तथैवान्ये न नृतुश्चाप्सरोगणाः वभुः पुण्यास्तथा वाताः सुप्रभो भूद्दिवाकरः जज्ज्वलुश्चाग्नयः शान्ताः शान्तादिग्जनिताश्वनाः ॐ जय जय श्रीमार्कण्डेय पुराणे सावर्णिके मनवन्तरे देवी माहात्म्ये शुम्भनाम दशमः।